प्रभाववत्तदिगि प्रणमन्ति न वा विधेर्विपाकात् ययि मे रङ्गनरेन्द्रपादुके त्वाम् उपजातम् अनुत्तमाङ्गमेषाम् उभयेषाम् अपि चित्रम् उत्तमाङ्गम् तव केशव पादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतिमः अस्त्रभूषणतयैव केवलं विश्वमेतत् अखिलं पिबति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसह धर्मचारिणी पादुके निखिलपातकश्चितम् त्वाम् अशेष जगताम् अधीश्वरी भावयामि भरताधिदेवता चूडाकपालव्यधिशङ्कदोषम् विमोचयिष्यन् इव विष्णुपद्याः कृतादर केशव पादरक्षे पिबर्ति बालेन्दु विभूषण त्वाम् त्वयैव नित्यं मणिपादरक्षे राजन्वति सृष्टिरियं प्रजानां श्रीराज्यदोषप्रशमाय नूनं निर्दिश्य सेनात विशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वं वरं धामनिजेन भूम्ना तवानुभावश्चुडकीकृतोऽयं भक्तैरजस्रं भवतीं तदानैः परस्य पुंसपदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तं सयन्ति स्वयमुत्तमाङ्गै शेषासमं शेषगरुत्पदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहात् अनुत्तं शयतां जनानां मूर्ध्निस्थिता दुर्लिभयो भवन्ति प्रशस्तवर्णावलयस्तधियाः भूमिश्रुतीनां भुवनस्य दात्री गुणैरनन्ता विपुला विभूद्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सगा शौरिपदावनि त्वम् स्थैर्यं कुलक्षोणिभृतां विदत्ते शेषादय त्वां शिरसा वहन्ति अदप्रसूता परमस्य पुंसः पृथिवीमहिम्ना मणिपादुके त्वम् दैत्यादिपानां बलिनां किरीटाः निक्षेपणं ते यदि नाभ्यनन्दन् रङ्गेश पादावनि रङ्गदाम्नः सोपानतां प्राप्य वहन्त्यमीत्वाम् एषो गरुत्मान् मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योम सदां पदानि त्वय्यायतन्ते यदिदं न चित्रम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यताया त्वम् अनन्यरक्षा सन्दृश्यसे विश्वभूमिरेका
अन्येषु पद्मा कमलासनाद्यै अंगेषु रंगाधिपदेश्रितेषु पदावनित्वा अधिगम्य जातम् पदम् मुरारे अधिदैवतम् नः क्षणम् सरोजे क्षणपादुके यः कृतादर किम् कुरुते भवत्या अकिञ्चनस्यापि भवन्ति शीघ्रम् ब्रूकिङ्करास्तस्य पुरन्तराद्याः वहन्ति ये माधव पादुके त्वाम् ऊह्यन्त एते दिवि निर्विघाताः हंसेन नित्यम् शरदप्रभासा कैलासगौरेण गगुद्मथा वा रुद्रम् श्रितो देवगणस्य रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वम् अन्यम् कयेश पादावनिते प्रभावः परस्य धाम्न प्रतिपादनार्हाम् वहन्ति विद्याम् मणिपादुके त्वाम् यतस्तवैवादिगमे प्रजानाम् दूरीभवत् उत्तरपूर्वम् अम्हः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् वासस्तधियो मणिपादरक्षे लक्ष्म्याम् अलकामपि अदरीकरोति पदेन विष्णो किमुतेतरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् करोषिताम् किम् त्वमवेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातत्वया गुप्तपदम् ब्रवावात् अन्वेषयन् आगमिकम् निधानम् मूर्ध्ना तदानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षात् अधिदैवतम् नः मूर्ध्ना सदा मदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसी विमुक्तेः पदवीम् अवयन्ति पादुके भवतीम् मूर्ध्ना सता मदस्तान् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीम् विमुक्तेः पदवीम् अवयन्ति पादुके भवतीम् इति श्रीरङ्गनाथपादुकासहस्रे प्रभाववत्ततिः तृतीया।